सर्वेभ्य महाविद्यालयेभ्य समागताः अतिथयः समागमिष्यमाणः अतिथयश्च भगवद्विधानां विदुषां सख्यताशीर्वादेन भगवत्याः शारदाम्बिकायाश्च कृपाकटाक्षेण अस्माकं ज्ञानदीप शिखा प्रज्वलिता अस्ति। धारा प्रवाहतया प्रायशः करुणा कालत् अद्यावधि सर्वदा भानुवासरे अस्मिन् काले एव अस्माकं कार्यक्रमः प्रचलति। तत्र भारतस्य भारतात् बहिः अपि ये तिष्ठन्ति संस्कृतज्ञाः ते सर्वे अत्र आगत्य स्वकीयं भाषणामृतं प्रयच्छन्ति च। लोकप्रिय व्याख्यानमाला भवति। इदानीं 30तमं व्याख्यानं प्रायशः भविष्यति। अस्माभिः भारतीय ज्ञान परंपरा मूढरीकृत्य इदानीं व्याख्यानानि आयोज्यन्ते। तत्र ये सूक्ष्म विषयाः सन्ति विभिन्नेषु शास्त्रेषु ते विषयाः एव तत्तत् शास्त्रीय विदुषां मुखारविन्दात् वयं तावत् श्रोतुं पारयामः। अस्मिन् क्रमे अद्य अस्माभिः सह संयुक्ताः सन्ति युवानः विद्वांसः न्याय व्याकरण काव्य धर्मशास्त्र ज्योतिषादि शास्त्रेषु तलस्पर्शिता येषां सर्वे भारतीयाः अनुभवन्ति। शास्त्रीय गोष्ठीषु अपि येषां महती प्रतिष्ठा वर्तते ते अद्य अस्माकम् अनुरोधं स्वीकृत्य समागताः सन्ति। आचार्यः शैलेश कुमार तिवारी महोदयाः इमे वाराणसीय काशी हिंदू विश्वविद्यालयस्य पारंपरिक संस्कृत विभागे व्याकरण विभागे कार्यरताः सन्ति। आचार्यत्वेन कार्यं कुर्वन्ति। किन्तु यदि वा वृत्तिः व्याकरणशास्त्रे वर्तते तथापि एतेषां गहनता ज्योतिषशास्त्रे पुराणे धर्मशास्त्रे काव्यमार्गे अपि विद्यते। महान्तः कवयः अपि सन्ति धर्मशास्त्रिणः सन्ति। अतः अद्य तु पुराणस्य एकं प्रसंगम् इतः पूर्वं ते अन्यत्र व्याख्यानं कृतवन्तः। अस्माकम् अनुरोधेन अत्रैव भारतीय ज्ञान परंपरायां तस्यैव विषयस्य पुनः चर्चा भवतु इति धिया अस्माभिः ते प्रार्थितः। अद्य विषयः भवति पद्म पुराणोक्त माता पितृ महत्व विषये का मनोवैज्ञानिक दृष्टि वर्तते। तर्हि मनोविज्ञान दृष्ट्या पद्म पुराणोक्तं माता पितृ महत्वम्। तर्हि वयं सर्वे जानीमः मातुः वैशिष्ट्यम् अस्ति पितुः अपि वैशिष्ट्यम् अस्ति। किन्तु पुराणकाराः यदा लिखन्ति तत्र मनोविज्ञान दृष्टि विद्यते एव। समाजस्य शृङ्खलितं वातावरणम् एव आविष्कर्तुं ते प्रयासं कुर्वन्ति सदा सर्वदा। तथैव तेषां तु अन्तर्दृष्टि आसीत्। अद्य तां दृष्टिम् उन्मोचयितुम् अस्माभिः सह सन्ति आचार्य शैलेश कुमार तिवारी महोदयाः। ते तु वाराणसी परंपरायाः विद्वांसः। इदानीम् अहम् अनुरुन्धे यत् अद्य अस्माभिः संयुक्ताः सन्ति आचार्य प्रमोद चंद्र मिश्रवर्याः। ये तु आध्यक्षं वक्ष्यन्ति। हरिकृष्ण सत्पथि महोदयानां तु श्रुति गौहरे ऑपरेशन जातम् एतदर्थं ते नागच्छन्ति। प्रशान्तमाला महोदय अपि अचिरात् आगमिष्यन्ति। इदानीं दुर्गासन रथ महोदय सम्प्रार्थ्यन्ते मंगलवाक्यम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। याते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्वान् विश्वतस्त्वमायक्ष्मया परीभुज अवतद्यधनष्टगो सहस्राक्षसते शुधे निशीर्य शल्यानां मुखाः शिवो न स्वमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वाने
मानो महान्तमुतमानो अर्भगं मान उक्ष्यन्तमुतमान उक्षितम् मानो वधेः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीर्षः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीर्षः मानो वीरान् रुद्रभामिनो वधेर्हविष्मन्तः सदमित्वा हवामहे। हरिः ओम्। धन्यवादाः दुर्गा शरणरथ महोदयाः। इदानीं मनोरुन्धे अस्माकम् आचार्याः प्रमोदचन्द्र मिश्रवर्याः अस्माकं सर्वेषां गुरवः नवीनकाव्यरचना क्षेत्रे मार्गदर्शकाः आचार्य प्रमोदचन्द्र मिश्रवर्याः सम्प्रार्थ्यन्ते। इदानीं सर्वेषां कृते स्वागतवाक्यं व्याहर। चतुर्मुखमुखं भोज वनहंस वधुर्मम मानसे राजतां नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः अस्माकं सर्वेषां मार्गदर्शकाः अस्यानुष्ठानस्य अध्यक्षाः आचार्याः हरे कृष्ण शतपथिपादाः। यदा यदा या कापि समस्या वर्तते तस्याः समस्यायाः समाधानार्थं ये सर्वदा तत्पराः भवन्ति तदर्थं वयं सर्वे सानन्दं सोत्साहं च तिष्ठामः। यदस्माकं कापि समस्या नागमिष्यतीति एवं भूतस्य अनुष्ठानस्य अध्यक्षपादाः आचार्य हरे कृष्ण शतपथि महाभागाः विश्वविश्रुताः विद्वांसः अस्माभिः सह सन्ति। अतः आदौ एवं भूतस्य महनीय कार्यक्रमस्य प्रारंभे तेषां कृते वयं स्वागतं व्याहरामः। व्यासश्रीपक्षतः समायोजितं भारतीय ज्ञान परंपरायाः तृतीय भागस्य 28तमं व्याख्यानं सम्प्रति प्रवर्तते। अस्मिन् क्षणे वयं अस्माकं अध्यक्षपादानां कृते स्वागतं सुस्वागतं व्याहरामः। येषां बुद्धौ समस्यानां समाधानं विजृम्भते सादरं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। जानन्ति भवन्तः व्यासश्री नामकम् अनुष्ठानमिदं समग्र विश्वस्य कृते मार्गदर्शकमस्ति। भारतीय ज्ञान परंपरायां उज्जीवयितुम् एवं भूतस्यानुष्ठानस्य अयं महान् प्रयासः सर्वथा श्लाघ्य एव। केवलं एतन्न अस्यानुष्ठानस्य अपरं वैशिष्ट्यं यथा कालं प्रारभते चतुर्थे वादने नाम चतुर्थे वादने यथा कालं च परिसमाप्तिमेति। समयस्य अनुसरणं यथा अनेन अनुष्ठानेन क्रियते न तथा अपरेण केनापि दृश्यते मन्यते च। अतः एवं भूतस्य अनुष्ठानस्य अद्य एकः गभीरतमः विषयः यश्च मनोविज्ञानरुषा पद्मपुराणोक्तं मातृपितृ महत्त्वम् इति विषयः निर्धारितोऽस्ति। अस्य ये उपस्थापकाः सन्ति आधारपुरुषाः सन्ति ते काशी विश्वविद्यालयस्य वन्दनीयाः आचार्याः। तेषां आदौ कार्यक्रमस्य प्रारंभे स्वागतं सुस्वागतं व्याहरामः। शैलेश तिवारी महाभागानाम् अस्माकं आधारपुरुषाणां तिवारी कुलसूर्याणां शैलेशानां विपस्थितां सस्नेहं स्वागतं कुर्वे
व्यासश्री ज्ञानमण्डपे वयं पश्यामः एवं भूतः यः कार्यक्रमः प्रचलति अस्य ये समन्वयकाः सन्ति बुद्धेश्वर षडङ्गिनः महता प्रयत्नेन समग्रं विश्वं मानसेन अटित्वा एते कार्यक्रमस्य संयोजनं कुर्वन्ति। एवं एकोऽपि रविवासरः नास्ति यत्र नवीनस्य विषयस्य आलोचना न जायते। अतः तेषां समन्वयकवर्याणां बुद्धेश्वर षडङ्गिनां वयं स्वागतं कुर्मः। समन्वयकधीराणां बुद्धेश्वर षडङ्गिनां सल्हादं स्वागतं कुर्वे व्यासपीठे बुधान्विते। एते भवन्ति धीराः तीक्ष्णबुद्ध्या कार्याणि संयोजयन्ति। तदर्थं तेषां वयं स्वागतं व्याहरामः। पुनश्च पश्यामः समग्रस्य भारतवर्षस्य न केवलं भारतवर्षस्य समग्रस्य विश्वस्यापि सर्वे संस्कृतप्रियाः विद्वांसः अत्र अंशग्रहणं कुर्वन्ति। यदा यदा संस्कृतस्य कृते कापि दुर्दशा दुस्थितिः समायाति तदा व्यासश्री नामकम् अनुष्ठानमिदं सहसा एव शिरः उत्तोलयति। समग्रं देशं एकत्रीकृत्य तस्य समाधानं कुरुते। एवं भूतस्यानुष्ठानस्य अस्मिन् कार्यक्रमे ये समवेताः सन्ति विद्वद्धौरेयाः न केवलं विद्वांसः अपितु गवेषकाः तथा छात्राः तथा नवचिन्तकाः तथा मार्गदर्शकाः तदा सुपण्डिताः सर्वेषां वयं स्वागतं कुर्मः कार्यक्रमे। उपस्थितानां बुधशेखराणां विद्याधराणां नवचिन्तकानां सुस्वागतं स्वागतमत्र कुर्वे श्रीव्यासपीठे विबुधाळि वन्द्ये। एवं भूते महनीये पीठे उपस्थितानां सर्वेषां कृते स्वागतं सुस्वागतं। जयतु भारतं जयतु संस्कृतम्। महानुभावानाम् आचार्य प्रमोद चंद्र मिश्र वर्याणामपि अत्र पटले स्वागतं राहरामः स्वागतं कुर्मः। अस्तु इदानीं तु सैव समयः समागतः। अस्माकम् आचार्याः मार्गे सन्ति। कदाचित् इंटरनेट क्लेशः भविष्यति तथापि विदुषां मुखारविन्दात् यत् अस्माकं कृते भविष्यति तदेव पर्याप्तमिति धिया वयं तावत् श्रोष्यामः। आचार्य शैलेश कुमार तिवारी महोदय सम्प्रार्थन्ते। इदानीं स्वकीयं वचनामृतम् उपस्थापयन्तु। मनोविज्ञान दृष्ट्या पद्म पुराणोक्तम माता पितृ महत्व। शैलेश जी। ध्वनि श्रूयते? श्रूयते उचितम्। एक बार वीडियो खोल दीजिए, उसका बाद फिर बंद करते हैं। खोल दीजिए तो ले लो। हाँ ठीक है अभी बस यात्रायामस्यात् एव वीडियो आफ् कृत्वा वदामि। अस्तु। परिचालितायाः व्यासश्री शतज्ञानदीप व्याख्यानमालायाः तृतीय पुष्पे
अद्य सभापतयः पूज्याः आचार्याः कार्यक्रमस्य प्रस्तावकाः महान्तः काव्यविदः विद्वांसः कवयः आचार्यः प्रमोद चंद्र मिश्र महोदयाः कार्यक्रमस्य समन्वयकाः अत्यन्तं कर्मठः संस्कृताय समर्पिताः अस्माकं सुहृदः महान्तः कवयः डॉक्टर बुद्धेश्वर श्रृंगी महोदयाः कार्यक्रमस्य संयोजकाः विद्वांसः आचार्यः प्रशांत कुमार महला महोदयाः पद्म पुराणोक्त दृष्ट्या महत्त्वम् इति विषयः वर्तते। वस्तुतः भवन्तः सर्वे जानन्ति यत् अस्माकं वाङ्मयं विशालं वर्तते। प्रत्येकं वाङ्मयस्य भागे मातुः पितुश्च महत्त्वं प्रतिपादितं वर्तते। यतोहि अस्माकं संस्कृतेः समुद्घोषः मातृदेवो भव पितृदेवो भव इति। अतः मातुः पितुः वैशिष्ट्यं यद्यपि सर्वेष्वपि शास्त्रेषु वर्णितम् अस्ति, पुराणानाम् उपरि यदि विचारं कुर्मः तदा 18 पुराणानि तावन्तेव उपपुराणानि औपपुराणानि आहत्य 270 संख्याकानि पुराणानि भवन्ति। मतान्तर सिद्धानि पुराणानि यदि तत्र परिगण्यन्ते तदा संख्या इतोपि अग्रे गच्छति। सर्वत्र मातुः पितुश्च वैशिष्ट्यं प्रतिपादितं वर्तते। तत्रापि न केवलं जीवित अवस्थायामेव अपितु मातुः पितुश्च परलोक गमनानन्तरम् अपि पितरौ प्रति अस्माकं यत् कर्तव्यं निर्दिष्टम् अस्ति तत् कर्तव्यमेव। किन्तु खेदस्य विषयः वर्तते यत् दुःखशतानि सोढ्वा माता एका माता 10 पुत्रान् पालयितुं शक्नोति, किन्तु 10 पुत्राः एकां मातरं पालयितुं न शक्नुवन्ति। अद्य अनाथालयः वृद्धालयः निर्मीयते। श्रवणकुमारस्य भूमौ अस्यां वृद्धालयः वृद्धाश्रमः निर्मीयते। अतः परं दुःखस्य किं वक्तुं शक्यते। एतावत् अस्तु। तर्हि सर्वेषु पुराणेषु मातुः पितुः वैशिष्ट्यं वर्णितं वर्तते। अस्माभिः पद्मपुराणम् आश्रित्य वक्तव्यम् अस्ति। पद्मपुराणमपि 5 खण्डेषु विभक्तम् अस्ति। अन्य दृष्ट्या अन्येषु अपि खण्डेषु विभक्तम् अस्ति, किन्तु एकया दृष्ट्या 5 खण्डेषु इदं पुराणं विभक्तं वर्तते। यतोहि विशालकायं पुराणं भवति स्कन्दपुराणम्। 81 श्लोकात्मकं भवति तत्पुराणम्। पितुः मातुः वैशिष्ट्यं महत्त्वं वर्णितं वर्तते। तदनुसारम् अत्र विषयः उपस्थाप्यते। यतोहि सम्पूर्णं पद्मपुराणम् अपि विशालकायं वर्तते। सर्वान् विषयान् अधिकृत्य एतावता कालेन वक्तुं न शक्यते। अतः सृष्टिखण्डस्य तत्रापि 52तमम् अध्यायम् आश्रित्य किञ्चित् प्रवच्मि। महोदयाः, तत्र ऋषयः द्विजाः भगवन्तं व्यासं पप्रच्छुः। पुण्यात् पुण्यतमं लोके सर्वधर्मेषु चोत्तमम्
किं कृत्वा मानवः स्वर्गं भुञ्जते चाक्षयं वद। अर्थात हे व्यास महोदय, पुण्यात् पुण्यतमं यत् किमपि पुण्यं वर्तते तत्र सर्वाधिकं पुण्यमयं यद् वर्तते कर्तव्यं, सर्वधर्मेषु च उत्तमं यत् कर्तव्यं वर्तते, यत् पुण्यं वर्तते, यत् कृत्वा मानवः अक्षयं स्वर्गं भुञ्जते। वस्तुतः पुण्य प्रयोज्यं यत् स्वर्गं भवति तत् पुण्यं क्षीयते, क्षीणे पुण्य मर्तलोकं विशन्ति इति गीतायाम् आह भगवान्। किन्तु अक्षय्यं स्वर्गं प्राप्नोति जनः यत् कृत्वा तत् अत्यन्तं पुण्यतमं कर्म किम् इति ऋषयः पृष्टवन्तः व्यासं, भगवन्तं व्यासं। तर्हि भगवान् व्यासः तत्र आह यत् पञ्चमहायज्ञाः वर्तन्ते। पञ्चमहायज्ञाः देवपूजनादयः प्रसिद्धाः सन्ति, भवन्तः जानन्ति। किन्तु तान् पञ्चमहायज्ञान् विहाय अन्ये पञ्चमहायज्ञाः महर्षि व्यासेन अत्र निरूपिताः। ते पञ्चमहायज्ञाः के सन्ति? तर्हि उच्यते पुराणे, पद्मपुराणे, पित्रोरर्चाथ पत्युश्च साम्यं सर्वजनेषु च मित्राद्रोहो विष्णु भक्ति रेते पंचमहामखाः। एते पंचमहामखाः महायज्ञाः सन्ति। एतेषु पंचमहायज्ञेषु पित्रोरर्चा अर्थात मातुः पितुः पूजनं, सम्मानः, आदरं, सेवा, अयं महायज्ञः वर्तते, प्रथमः महायज्ञः। द्वितीयः महायज्ञः पत्युः, स्त्री द्वारा पत्युः सेवा, द्वितीयः महायज्ञः। साम्यं सर्वजनेषु च, सर्वेषु जनेषु, शत्रुषु मित्रेषु उदासीनेषु वा सर्वत्र समता दृष्टि, समान दृष्टिः, साम्यं भवेत्, सोऽपि तृतीयः महायज्ञः इति कथितम्। महायज्ञः सः कथितः, निगदितः। चतुर्थः महायज्ञः मित्राद्रोहः। मित्रैः सह द्रोहः न कर्तव्यः। यदि मित्रैः शुभचिन्तकैः सह द्रोहः न क्रियते तर्हि अयं चतुर्थः महायज्ञः। पंचमः महायज्ञः विष्णु भक्ति, भगवत भक्तिः पंचमः महायज्ञः। तर्हि एतेषु पंचमहायज्ञेषु प्रथमः महायज्ञः मातुः पितुः सेवा। तत्र भगवान् व्यासः कथयति ऋषीन् उद्दिश्य यत् प्राक् पित्रोरर्चया विप्रा यद्धर्मं साधयेन्नरः न तत् क्रतुशतैरेव तीर्थयात्रादिभिर्भुवि। अर्थात मातुः पितुः सेवाम् अकृत्वा, सम्मानम् अकृत्वा, मातरं पितरम् उपेक्ष्य यदि कश्चित् जनः यज्ञं करोति तर्हि एकं यज्ञं द्वौ यज्ञौ नहीं, यज्ञ शतानि कृत्वा, यज्ञ शतैरपि, यज्ञ शतानि कृत्वापि, तीर्थयात्रा शतानि कृत्वापि नहि सद्धर्मं साधयितुं शक्नोति। अर्थात मातरं पितरम् उपेक्ष्य कियतोपि यज्ञान् जनः करोतु नाम तेन कल्याणं न भवितुमर्हति। मातुः पितुः सेवां कृत्वैव मातरं पितरं सन्तोष्य एव देवयज्ञः क्रियते, तीर्थयात्रादिकं क्रियते वा तत्सार्थकं भवति, नान्यथा कश्चन उपायः वर्तते। अतएव तस्मिन्नेव क्रमे एकः श्लोकः आगतः अस्ति। यः श्लोकः प्रसिद्धः वर्तते। पिता धर्मः पिता स्वर्गः। पिता धर्म, स्वर्ग शब्दः उभयलिंगे प्रायः प्रयुज्यते। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। यदि पिता प्रसन्नः, अत्र पितृपदं मातुरपि उपलक्षणं वर्तते। पिता प्रसन्नः अस्ति, माता प्रसन्ना अस्ति तर्हि सर्वे देवाः प्रसन्नाः सन्ति। यदि माता अप्रसन्ना, पिता दुःखितः अप्रसन्नः, तदा कोऽपि देवः किमपि कर्तुं नार्हति। किं बहुना
तत्र अग्रे उच्यते पितरो यस्य तृप्यन्ति सेवया च गुणेन, यस्य सुपुत्रस्य सेवया गुणेन च पितरो तृप्यन्ति, अर्थात माता तृप्ता भवति, पिता तृप्तः भवति, अन्ये पितृकोटौ ये भवन्ति ते तृप्ताः सन्ति। तर्हि तादृशस्य पुत्रस्य विषये अग्रे उच्यते तस्य भागीरथी स्नानम अहन्नः निवर्तते, अर्थात तादृशः मातृसेवकः पितृसेवकः पुरुषः यदि गृहे निवसति तर्हि तत्रापि मन्ये प्रतिदिनं भागीरथी स्नानं गंगा स्नानं करोति, अर्थात गंगा स्नान जनित पुण्य भाग स भवति, पुण्यम स लभते यः मातरं पितरं च सेवते। तीर्थानि बहूनि सन्ति, संख्यया परिच्छेतुम् अशक्यानि प्रायः सन्ति तीर्थानि, बहूनि तीर्थानि सन्ति। सर्वेषु तीर्थेषु केनापि गन्तुं न शक्यते, किन्तु माता कीदृशी अस्ति तद्विषये तत्रैव पद्मपुराणे भगवान् व्यास आह यत् सर्वतीर्थमयी माता, सर्वतीर्थमयी माता सर्वदेवमयः पिता, मातरं पितरं तस्मात् सर्वयत्नेन पूजयेत्। अत्र मनोवैज्ञानिकं महत्त्वं किमस्ति तत्पश्चात् चर्चा करिष्यते। इदानीं यत् लिखितं तस्य भावः प्रकाश्यते। विद्वांसः सर्वे जानन्ति, किन्तु एतद् व्याजेन ये न जानन्ति ते जानीयुः। तथा च अस्माकं भारतदेशे वृद्धाश्रमस्य आवश्यकता न भवेत् इति उद्देश्यं। तो सर्वतीर्थमयी माता तीर्थानि गच्छत्, कश्चित् गन्तुमिच्छति गच्छतु नाम, तीर्थगमनमपि आवश्यकं, किन्तु मातरं पितरम् उपेक्ष्य तीर्थगमनं नोचितम्। सर्वतीर्थमयी माता वर्तते, अतः सर्वयत्नेन केनापि प्रकारेण मातुः पितुः पूजा करणीया, सेवा करणीया। मातरम् अस्मिन् एव क्रमे भगवान् व्यासः कथयति यत् मातरं पितरं चैव यस्तु कुर्यात् प्रदक्षिणम् प्रदक्षिणीकृता तेन सप्तद्वीपा वसुंधरा, अर्थात येन सुपुत्रेण देवबुद्ध्या मातुः पितुः परिक्रमा कृता येन पुत्रेण तेन संपूर्णायाः वसुधायाः पृथिव्याः एव प्रदक्षिणा कृता। साक्षात् उदाहरणमस्ति गणेशः। भगवान् गणेशः अद्यापि प्रथमां पूजां लभते मातुः पितुः परिप्रदक्षिणावशादेव। जानुनी करौ यस्य पितृः प्रणमतः शिरः निपतन्ति पृथिव्यां च सोक्षय्यां लभते दिवं तयोश्चरणयोर्यावत् रजश्चिह्नानि मस्तके प्रतीके च विलग्नानि तावत् पूतः सुतस्तयोः। किं बहुना यथा गुरोः पादोदकं गृह्यते भगवतः पादोदकं गृह्यते चरणामृतं गृह्यते तथैव मातुः पितुः अपि चरणामृत विधानमत्र कृतं वर्तते। पादारविन्द सलिलं यः पित्रोः पिबते सुतः, यः सुतः पित्रोः पादारविन्द सलिलं चरणामृतं पिबते, पिबते इति आर्ष प्रयोगः, तस्य पापं क्षयं याति जन्म कोटि शतार्जितं। कोटि शतार्जितं जन्म कोटि शतार्जितं यत् पापं तत् सर्वमपि पापं क्षयं याति। एतावत् महत्त्वं वर्तते मातुः पितुः शास्त्रेषु। तत्र यदि कश्चित् जनः पितरौ न सेवते, पित्रोः उपेक्षां करोति, तस्य परिणामः कः इति विषये उच्यते। पितरौ लङ्घयेत् यस्तु वचोभिः पुरुषाधमः निरये च वसेत् तावत् यावदाभूत संप्लवम्, अर्थात यह कुपुत्रः पितरौ लङ्घयेत् वचोभिः बाल्या पितरौ लङ्घयेत्, लङ्घयेत् अर्थात मातुः पितुः वार्तां न शृणोति यह कुपुत्रः, सः पुरुषाधमः पुरुषेषु अधमः, यावत् जीवति जीवति अनन्तरं निरये वसेत् नरके तस्य वासः भवति पुत्रस्य। कियत् कालपर्यन्तं नरके वसति चेदुच्यते यावदाभूत संप्लवम्, आभूत संप्लवम् यावत्, यावत् अर्थात यावत् प्रलयः न भवति
तावत काल पर्यंतम स नरके निवसति। यह मातुः पितुः आज्ञाम न मन्यते, आज्ञायाः उल्लंघनं करोति यः। अतएव उक्तम पित्रोरनर्चनं कृत्वा भुङ्क्ते यस्तु सुताधमः। यः पुत्राधमः स्वयं भुङ्क्ते मातरं पितरं न भोजयति न सेवते सः कृमिकूपेऽथ नरके, नरकेऽपि कृमिकूपे कल्पान्तमुपतिष्ठति, एककल्पपर्यन्तं तस्य तस्मिन् कृमिकूपे वासः भवति। एतादृशी निंदा श्रूयते शास्त्रेषु महोदय। किंच पिता यदि रुग्णः स्यात् हाँ शैलेश जी, आवाज नहीं आ रही, नेटवर्क प्रॉब्लम आ गया था। ध्वनि श्रूयते वा? हाँ इदानीं श्रूयते। ओहो, मध्ये व्यवधानम् आगतमस्ति आसीत् किम्? आम् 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 आम्, अस्तु, अग्रे सारम्। अस्तु अस्तु, तो बहुविधं महत्त्वं तत्र प्रतिपादितं वर्तते। तस्मिन्नेव क्रमे उक्तं नाराध्य पितरौ पुत्रस्तीर्थदेवान् भजन्नपि तयोर्न फलमाप्नोति कीटवत् रमते महिम्। यः पुत्रः पितरौ नाराध्य, पित्रोः आराधनं परित्यज्य तीर्थानि भजति, देवान् वा भजति यः पुरुषः, तयोः न फलमाप्नोति, न तो देव सेवायाः फलमाप्नोति न वा तीर्थ सेवायाः फलमाप्नोति, केवलं कीटवत् रमते, कीड़े मकोड़े की तरह कीटवत् रमते, न तस्य कल्याणं भवति। यः पितरु उपेक्ष्य तीर्थानि सेवते देवान् भजति वा। तस्मिन्नेव क्रमे व्यासः भगवान् उवाच एकां कथां श्रावितवान् यत् श्रूयतां भो ऋषयः, भवद्भिः श्रूयतां। पुरासीच्च द्विजः कश्चिन् नरोत्तम इति स्मृतः, पितरावनादृत्य गतोऽसौ तीर्थसेवया। एकः नरोत्तम नामा ब्राह्मणः आसीत् कश्चित्। सः ब्राह्मणः पितरौ अनादृत्य तीर्थं प्रति गतवान्। सः तीर्थं गतवान्, तत्र साधनामपि कृतवान्, साधना बलेन सिद्धिम् अपि प्राप्तवान्। तस्य नरोत्तमस्य पार्श्वे एतादृशी सिद्धिः प्राप्ता यत् सः तीर्थं प्रति भ्रमति स्म, किन्तु यत्र कुत्रापि गच्छति स्म स्नानादिकं कृत्वा वस्त्रम् एवमेव आकाशे क्षिपति स्म। तथा च यत्र यत्र सः गच्छति स्म नरोत्तमः, तत्र तत्र आकाशमार्गेण स्वतः तस्य वस्त्राणि गच्छन्ति स्म। तत्र वस्त्रस्य वहनस्य आवश्यकता नासीत्, न वा वस्त्रं शुष्कं भवेत् तदर्थं किमपि साधनम् अपेक्षितं नासीत्। यत्र यत्र सः गच्छति स्म पृष्ठे पृष्ठे वस्त्राणि तस्य गच्छन्ति स्म, आकाशमार्गे एव वस्त्राणि शुष्कानि भवन्ति स्म। एतादृशी सिद्धिः आसीत्। कदाचित् सः नरोत्तमः तया सिद्ध्या अहंकारग्रस्तः जातः, यत् अहो अहं तु महान् सिद्धः। यदा अहंकारः समागतः तस्य नरोत्तमस्य पार्श्वे, तदा अहंकारेण एकदा गगने उपरि
मुखं कृत्वा पश्यति स्म तावत् एव एकः बकः आगतः तथा च बकेन मलत्यागः कृतः तस्य नरोत्तमस्य मुखे। यदा तस्य नरोत्तमस्य मुखे बकेन मलत्यागः कृतः तर्हि तेन स विप्रः नरोत्तमः अत्यन्तं क्रुद्धो जातः तथा च तस्मै बकाय शापं दत्तवान्। तस्य नरोत्तमस्य शापेन बकः दग्धः जातः, किन्तु सः नरोत्तमः सिद्धिविहीनः जातः। यदा शापं दत्तवान् तदा शापप्रभावेण बकस्तु दग्धः, भस्मसात् जातः बकः, किन्तु तस्य प्रभावेण या सिद्धिः आसीत् गगने वस्त्रोड्डयनस्य सिद्धिः, सा सिद्धिः तत्रैव नष्टा जाता। यदा तस्य सिद्धिः नष्टा जाता तदा अत्यन्तं व्याकुलः जातः स नरोत्तमः ब्राह्मणः। व्याकुलः जातः तस्मिन्नेव काले आकाशवाणी बभूव यत् भो नरोत्तम चिन्ता मा कुरु त्वम् इतोपि अग्रे गच्छ। एकः चाण्डालः अस्ति मूक नाम, तस्य मूक नामकस्य चाण्डालस्य पार्श्वे गच्छतु। भवता इतः परं किं कर्तव्यमस्ति, कथं वा पुनः सिद्धिः अवाप्स्यते भवता, तत्सर्वमपि सः मूकः चाण्डालः बोधयिष्यति। भवता तत्रैव गन्तव्यम्। तर्हि तत् श्रुत्वा नरोत्तमः चाण्डालं प्रति, मूकं चाण्डालं प्रति गतवान् नरोत्तमः। तत्र गत्वा सूचितवान् यत् अहम् आगतोऽस्मि, मम काचित् जिज्ञासा वर्तते, तस्याः समाधानं कुरु। जिज्ञासा इयमेव यत् मदीया सिद्धिः कथं लुप्ता, पुनः कथं प्राप्स्यते, अथ च मम अग्रे कर्तव्यं किमस्ति, मया किं करणीयम्। तर्हि सः नरोत्तमः चाण्डालस्य द्वारं गृहं गतवान्। तत्र गत्वा चाण्डालम् आहूतवान्, किन्तु चाण्डालः नागतः। चाण्डालः उक्तवान्, पित्रोरर्चां करोम्यद्य कथमायामि तेन्तिकम् अर्चयित्वा तु पितरौ कृत्यन्ते कर्माणि वै। भो ब्राह्मण, इदानीम् अहं पित्रोः सेवां करोमि, अर्चां करोमि, अतः इदानीम् आगन्तुं न शक्नोमि। यद्यपि भवान् अतिथिः, तथापि पित्रोः सेवां करोमि। सेवां कृत्वा अहम् आगच्छामि। भवते यत् कृत्यं यदातिथ्यं तदपि करिष्यामि, किन्तु तावत् प्रतीक्षताम्। तिष्ठ मे द्वारदेशे च आतिथ्यं ते करोम्यहम्। चाण्डालस्य वाक्यं श्रुत्वा नरोत्तमः ब्राह्मणः क्रुद्धो जातः। यदा ब्राह्मणः क्रुद्धः जातः तदा मूकचाण्डालः उक्तवान्, किं कुप्यसि वृथा विप्र, न बकोऽहं तवाधुना, कोपः सिद्ध्यति ते तावत् बके नान्यत्र किंचन। महोदय, कोपं मा कुरु। ब्राह्मण, अहं बकः नास्मि यद् भवतः शापेन दग्धो भविष्यामि। भवतां शापः बके एव निपतिष्यति, सफलो वा भविष्यति, नान्यत्र। भवान् मम पार्श्वे आगतवान् अस्ति, कथं मम सिद्धिः लुप्ता, अग्रे किं कर्तव्यम् अस्ति इति सर्वम् अहं जानामि, किन्तु पितरोः सेवायाः अनन्तरमेव अहम् आगमिष्यामि। भवान् प्रतीक्षताम् अथवा इतः अग्रे गम्यताम्। काचित् पतिव्रता मार्गं बोधयिष्यति। इदं श्रुत्वा स नरोत्तमः ततः गन्तुं यत्नवान्। तावदेव किं दृष्टं तत्र तेन नरोत्तमेन, यत् सः चाण्डालः मातुः पितुः
सर्वतोभावेन समर्पणेन सेवां करोत्येव तस्य गृहे भगवान् नारायणः नारायणस्य भगवतः विग्रहः अत्यन्तं सुन्दरी मूर्तिः अत्यन्तं सुन्दरः विग्रहः निराधारः एवमेव आकाशे प्रकोष्ठस्य आकाशे स्थितः वर्तते विग्रहः भगवतः। दृष्ट्वा आश्चर्यम् अनुभूतवान् यत् भगवतः अस्य विग्रहस्य कृते कोऽप्याधारः नास्ति, निराधारः एवमेव तस्य गृहे अयं सुन्दरः विग्रहः कथं स्थितः अस्ति इति विचारितवान्। दृष्ट्वा तावदेव तस्य चाण्डालस्य गृहात् एकः सुन्दरः ब्राह्मणः बहिरागतः। सः ब्राह्मणः भगवान् विष्णुरेव आसीत्, ब्राह्मणरूपेण आगतः। तं ब्राह्मणं दृष्ट्वा सः उक्तवान् नरोत्तमः यत् अस्य चाण्डालस्य गृहे भवान् ब्राह्मणः कथं निवसति? तर्हि तेन मातुः पितुः महत्त्वं प्रदर्शितं तेन ब्राह्मणेन ब्राह्मणरूपिणा भगवता यत् मातुः पितुः सेवाम् अयं करोति तद्वशीभूतो हम अत्र वसामि इति। सः उक्तवान् नरोत्तमः यत् अनेन चाण्डालेन कथितं यत् पतिव्रतां प्रति गच्छतु, काचित् पतिव्रता नारी मार्गं बोधयिष्यति। तर्हि पतिव्रता का अस्ति अहं न जानामि, भवान् मां बोधयतु। तर्हि ब्राह्मण रूपधारी भगवान् नारायणः उक्तवान् यत् पतिव्रता का भवति। प्रायः पंचभिः षड्भिर्वा श्लोके पतिव्रतायाः लक्षणम् उक्तम्। अनन्तरम् उक्तं यत् अष्टौ पत्न्यः सन्ति, ते तासु एका पत्नी न श्रूयते आसीत्। तत्रापि गत्वा ब्राह्मणः अहं स्वकीय जिज्ञासायाः समाधानाय आगतवान् अस्मि, आयातु मम जिज्ञासायाः समाधानं करोतु इति। सा पतिव्रता उवाच यत् हे विप्र, इदानीम् अहं पत्युः सेवायां संलग्ना अस्मि, प्रतीक्षताम्, इतः निवृत्ता भूत्वा तत्र अहम् आगमिष्यामि। अथवा यदि शीघ्रम् उत्तरं वाञ्छति भवान् तदा इतोप्यग्रे गम्यताम्। अग्रे एकः तुलाधारः वर्तते, सः तुलाधारः भवतः जिज्ञासायाः समाधानं करिष्यति। इत्थमुक्त्वा सा पतिव्रता पुनः पतिसेवायां संलग्ना जाता। तावत् तत्र ब्राह्मणः दृष्टवान्, नरोत्तमः दृष्टवान् यत् तस्याः पतिव्रतायाः गृहात् स एव ब्राह्मणः, यः ब्राह्मणः मूकचण्डालस्य गृहे दृष्टः आसीत्, स एव ब्राह्मणः तस्याः पतिव्रतायाः गृहादपि बहिरायाति, न तस्याः गृहम् अन्तः गच्छति। तर्हि नरोत्तमः विचारितवान् यत् बकस्य या वार्ता, यः दाहः जातः अस्ति तद्विषये किमपि मया नोक्तं, तथापि इयं पतिव्रता कथं जातवती। अस्तु, गन्तुम् इच्छां कृतवान्, गन्तुं समुद्यतः, किन्तु कुत्र तस्य गृहम् अस्ति इति न जानाति सः नरोत्तमः। तर्हि तस्मिन्नेव काले पुनः तस्याः गृहात् सः ब्राह्मणः बहिरायाति। ब्राह्मणः तुलाधारं प्रति, ब्राह्मण इत्युक्ते भगवान् नारायणः,
तुलाधारस्य परिचयं दत्तवान्, तथा च उक्तवान् चलतु अहमपि भवता सह चलामि इति। नरोत्तमः तुलाधारस्य गृहं गतवान्। तुलाधारोऽपि अत्यन्तं व्यस्तः। तुलाधारस्य वैशिष्ट्यं किमासीत् तदपि तत्र वर्णितम् अस्ति, इदानीं तद्विषये नोच्यते। तुलाधारस्य गृहं यदा नरोत्तमः गतवान् तर्हि तुलाधारोऽपि स्वकर्तव्ये संलग्नः आसीत्। स उवाच, यत् इदानीं मम समयः नास्ति पार्श्वे, यदि शीघ्रम् उत्तरं वाञ्छति भवान् तदा इतोपि अग्रे गच्छतु। एकः सज्जनाद्रोहकः अर्थ अस्ति, अद्रोहकः, तस्य पार्श्वे गच्छतु। भवतः सिद्धिः कथं लुप्ता, पुनः कथम् आयास्यति, अथ च अग्रे कल्याणमार्गः कः, कथं किं कर्तव्यमस्ति भवतः, तत्सर्वमपि सः अद्रोहकः बोधयिष्यति अथवा प्रतीक्षा क्रियतामिति। ततः पुनः सब नरोत्तमः प्रस्थितवान् तुलाधारस्य गृहात् पुनः अद्रोहकस्य गृहं प्रति प्रस्थितवान्। मध्ये स एव ब्राह्मणः पुनः आगतः। स ब्राह्मणः इत्युक्ते भगवान् नारायणः एव आसीत्, किन्तु रूपं धृत्वा ब्राह्मणरूपी स समागतः। सः ब्राह्मणः उक्तवान् यत् चलतु अहम् अद्रोहकस्य गृहं दर्शयामि। नरोत्तमः पृष्टवान् यत् अयम् अद्रोहकः एतादृशः सिद्धः कथं जातः, किं वैशिष्ट्यम् अद्रोहकस्य यत् मम जिज्ञासायाः समाधानं सः करिष्यति। अद्रोहकस्य यद् वैशिष्ट्यम् आसीत् तद् भगवान् नारायणः ब्राह्मणरूपी तत्र उवाच, कथितवान्। अद्रोहकः तादृशः धार्मिकः सत्यनिष्ठः आसीत् यत् तत्रत्यः यः राजकुमारः आसीत्, यत्र अद्रोहकः निवसति स्म, तत्र यः राजकुमारः आसीत् तस्य सुन्दरी पत्नी आसीत्। एकदा राजकुमारेण बहिर्गन्तव्यम् आसीत् अकस्मात्, तर्हि पत्नी कुत्र तिष्ठेत् इति समस्या आसीत्। सः राजकुमारः पत्नीं गृहीत्वा तस्य अद्रोहकस्य पार्श्वे आगतवान्। राजकुमारः तथा च अद्रोहकं निवेदयत् यत् भवान् मम पत्नीं स्वपार्श्वे स्थापयतु यावद् अहं नागमिष्यामि। तत्र सुन्दरः संवादः जातः अस्ति। अद्रोहकेन उक्तं यत् अहं भवतः भ्राता नास्मि, तातः नास्मि, सम्बद्धः नास्मि, कथं मम पार्श्वे स्वपत्नीं स्थापयिष्यति भवान्। यदि स्थापयिष्यति तदा अस्याः स्त्रियाः रक्षणार्थं मया अनुचितोपि व्यवहारः कर्तव्यः भवति चेत् करिष्यति। किं भवान् सोढुमर्हति वा। सः राजकुमारः विचार्य उक्तवान् यत् हे अद्रोहक, एषा पत्नी तव पार्श्वे एव स्थास्यति। अहं गच्छामि, यावद् आगमिष्यामि तावत् एषा स्त्री, एषा पत्नी भवता एव सुरक्षणीया इति। सः गतवान्, किन्तु सः अद्रोहकः यदा शेते स्म तदा एकस्मिन् पार्श्वे पत्नी भवति स्म, अपरस्मिन् पार्श्वे राजकुमार पत्नी भवति स्म। 6 मासपर्यन्तं तथा शयनं कृतवान्, किन्तु कश्चन अपि दुर्विचारः तस्य मनसि, अद्रोहकस्य मनसि नागतः। 6 मासानन्तरं राजकुमारः आगतवान्। राजकुमारः पत्नीं गृहीतवान्, किन्तु ग्रामीणाः केचन अपवदन्ति स्म, केचन कथयन्ति स्म हो अयं राजकुमारः, किन्तु अस्य पत्नी अद्रोहकस्य पार्श्वे शेते स्म। इत्थं लोकापवादः यदा जातः तदा आत्मपरीक्षणार्थं वह्नौ प्रविष्टवान् स अद्रोहकः। अग्निपरीक्षा तेन दत्ता। सर्वे देवाः आगताः। देवाः आगत्य अद्रोहकं सम्मानितवन्तः। एतादृशः अद्रोहकः वर्तते, भवान् चलतु, अहं तस्य गृहं दर्शयामि, तत्र अवश्यं समाधानं भविष्यति।
इत्थं भगवता सह नरोत्तमः तद्गृहं गतवान्। तेनापि उक्तं यत् अहं कार्यव्यस्तोऽस्मि, शीघ्रम् उत्तरं वाञ्छितं चेत् अग्रे गच्छतु, एकः वैष्णवः पुरुषोत्तमः प्राप्स्यते, स एव बोधयिष्यति। इत्थम् अग्रे गतवान्, तत्र भगवान् दृष्टवान्। इत्थं प्रकार कथा वर्णिता अस्ति। अन्ते तत्र भगवान् उपदिष्टवान् यत् भोः, भवान् यतः यात्राम् आरब्धवान् तस्य मूकचाण्डालस्य पार्श्वे गच्छतु, जिज्ञासायाः समाधानं तत्रैव भविष्यति। अथ च भवतः या जिज्ञासा वर्तते तद्विषये अहं किञ्चित् वदामि। भवतः सिद्धिः लुप्ता, इदानीं महत् तपः क्रियते भवता, तथापि सा सिद्धिः न अवाप्यते, न वा कल्याणमार्गः दृश्यते। तत्र कारणं किम्? तर्हि तत्र सुन्दरः एकः श्लोकः वर्तते। किन्तु ते पितरौ पूजाम् आप्नुतो न त्वया नघ, पूजयित्वा तु पितरौ पश्चात् यास्यसि मत्तनुम्। तत्र भगवान् आत्मपरिचयमपि दत्तवान्, तत्र प्रकटितः सञ्जातः भगवान्। तथा च भगवान् उक्तवान् यत् भवान् पितरौ सम्मान्य पूजयित्वा अनन्तरं मां प्राप्स्यति। यावत् पित्रोः सेवा न क्रियते, पित्रोः सम्मानः न क्रियते, तावत् मम भगवतः प्राप्तिरपि दुर्लभा। पश्चात् यास्यसि मत्तनुम्, तयोर्निश्वासवातेन मन्युना च भृशं पुनः तपः क्षरति ते नित्यं, तस्मात् पूजयतौ द्विज। तव मातुः पितुः निश्वासेन सह तव पुण्यस्य क्षयः भवति, अतः तौ गत्वा सन्तोषय सेवय। मध्ये मध्ये स्वरभङ्गः न जायते। बाधेयम्, भगवान कहते हैं यत् यद्यपि भगवतः नाम्नि तादृशी संख्या तादृशी महत्ता वर्तते यत् भगवत् नाम्ना सर्वाणि पापानि समाप्तानि भवन्ति, किन्तु भगवान् स्वयं अत्र कथयति यत् मातुः पितुः सेवां यः न कृतवान्, अपेक्षां कृतवान्, अनादरं कृतवान्, तस्य नरकवासः सुनिश्चितः वर्तते। तस्य नरकवासम् अहं न बाधे। न केवलम् अहमेव, न धाता न च शङ्करः, भगवान् शङ्करोऽपि तस्य नरकगमनात् न अवरोधुं शक्नोति, भगवान् शङ्करोऽपि। तस्मात् त्वं पितरौ गच्छ, कुरु पूजां प्रयत्नतः, ततस्त्वं हि तयोरेव प्रसादान् मत्पदं व्रज। इत्थं भगवान् प्रेरितवान्। तथा च मूकः कथम् एतादृशः जातः, शुभा वा कथं तादृश सामर्थ्य सम्पन्ना जाता। तत्र भगवान् उवाच यत् पित्रो भक्तः सदा मूकः, अतएव तस्य व्यवहारेण अहं सन्तुष्टोऽस्मि, अतएव तस्य गृहे अहं नित्यं निवसामि। यद्यपि सः चाण्डालः, किन्तु वृत्तस्थो योऽपि चाण्डालस्तं देवा ब्राह्मणं विदुः। ब्राह्मणतुल्यः एव स वर्तते, यतोहि स्वकर्तव्यारूढः वर्तते, मातुः पितुः सेवकश्च वर्तते। अतः तस्य गृहे अहं नित्यं निवसामि। अपि च मूकस्य सदृशो नास्ति लोकेषु पुण्यकर्मतः। तत्र पुण्यं कर्म मातुः पितुः सेवारूपम्। तत्कर्मतः मूकस्य सदृशः नास्ति लोकेषु। कथं? तेन किं कृतं मूकेन? पित्रोः भक्ति परो नित्यं जितं तेन जगत्त्रयम्। अर्थात मातृभक्त्या पितृभक्त्या लोकत्रयमपि जितं वर्तते तेन। पुण्यत्वाच्च त्वया
आसीत् अथ च मम अनुग्रह आसीत्, अतएव अहं भवतः समक्षम स्थितोऽस्मि, मार्गदर्शनं करोमि। भवान् तत्र गच्छतु, मातुः पितुः सेवां करोतु। पितृः भक्तिपरः शुद्धश्चाण्डालो देवताङ्गतः। पितृः भक्तिपरः मातुः पितुः सेवां कृत्वा चाण्डालो देवताङ्गतः। अयं चण्डालः पितुः मातुः परं तीर्थं देवदेवेषु नैव हि पितृरर्चा कृता येन स एव पुरुषोत्तमः येन पितुः अर्चा कृता इति। अतः भवान् गच्छतु, मातुः पितुः सेवां करोतु, अनन्तरं पुनः अहं प्राप्तो भविष्यामि। पितृराज्ञा च देवस्य गुरुराज्ञा समं फलम् इत्यादिना वर्णितमस्ति। समयः प्रायः पूर्णः सञ्जातः इति। अन्ते समः मातृसेवकः पितृसेवकः यः पुत्रः भवति स मत् समः वर्तते, तत्सदृशः अन्यः कोऽपि नास्ति। प्रति पुत्रः स्नेहं कुर्यात्, पुत्रः मातरं प्रति पुत्रवत् स्नेहं कुर्यात् इति। तत्र देववत् पूजयेत् तातं स्नेहं कुर्यात् च पुत्रवत्, न लङ्घयेत् वचस्तस्य मनसापि कदाचन। किं बहुना अद्यत्वे समाचारपत्रे अस्माभिः पठ्यते यत् पितुः मातुर्वा देहावसाने शवयात्रायामपि पुत्रः सम्मिलितो न भवति। महद्दुःखमेतत्। तत्र लिखितमस्ति, तत्र पुराणस्य वचनमस्ति यत् पितरि मृते सति तस्य शववहनं यः पुत्रः करोति, शववहनं, तर्हि एकैकस्मिन् पदे अश्वमेधयज्ञफलं लभते स पुत्रः। पितुर्मृतस्य देहं तु वहेद् यस्तु सुतो बलि, पदे पदे श्वमेधस्य फलं प्राप्नोत्यसंशयम्। इत्थं तत्र मातुः पितुः महिमा वर्णितः वर्तते। भगवान् स्वयं तत्र उवाच यत् मातुः पितुः प्रभावः अस्ति यत् चण्डालोऽपि देवतातुल्ये सर्वसिद्धिः प्राप्तुं शक्यते, सर्वम् अभीष्टं लब्धुं शक्यते मातुः पितुः सेवया इति। अतः मातुः पितुः सेवा अवश्यं करणीया। एतत् केवलं 52तमस्य अध्यायस्य सारांशः मया अत्र निगदितः। एवमेव 18 अध्याये तस्मिन्नेव खण्डे नन्दा नाम्नी काचित् गौः वर्तते, तत्कथा माध्यमेनापि मातुः महत्त्वं वर्णितमस्ति। नास्ति मातृ समो नाथ इति तत्र कानिचन पद्यानि सन्ति। तत्रापि दर्शितमस्ति यत् कथम् एकस्याः गौः वत्सः मातुः रक्षणार्थम् आत्मानं व्याघ्रस्य पुरतः उपस्थापितवान् इति। अत्यन्तं सुन्दरं तत्र वर्णनं जातमस्ति। किन्तु वस्तुतः अहमपि यात्रायाम् अस्मि, मम ट्रेन् यानस्य आगमनं मन्ये सद्यः भवत्येव। अतः पुनः कदाचित् अस्य इदानीं तु कथा श्राविता संक्षेपेण, किन्तु तत्र किं रहस्यमस्ति, मनोवैज्ञानिकतत्त्वं वा किं वर्तते, अथ च न केवलम् अस्मिन्नेव अध्याये अस्य खण्डस्य, अपि तु अस्य अन्येषु खण्डेषु अन्येषु अध्यायेषु वर्णितः अयं विषयः वर्तते। कदाचित् विस्तरेण पुनः उपस्थापयिष्यामि। अस्माकं मित्रवर्यैः बुद्धेश्वर महाभागैः मह्यमयम् अवसरः प्रदत्तः। वस्तुतः तान् प्रति अहं सर्वदैव कृतज्ञोऽस्मि, यतोहि तेषां मयि महान् स्नेहः, नैसर्गिकः स्नेहः तिष्ठति इति मम सौभाग्यं वर्तते। इदानीम् अहं क्षमां याचे, यतोहि समयः समाप्तः अस्ति, यानम् आयाति इति कृत्वा अहम् अग्रे गच्छामि। पुनः कदाचित् मेलनं भविष्यति। शीघ्रं वदने यत्र कुत्रचन स्खलनं स्यात् तत् सर्वं क्षन्तव्यं भवद्भिः बुधैः। पुनः कदाचित् मिलनं भविष्यति, पुनः विचाराः आगमिष्यन्ति। अथ च
कल्पः अत्यन्तम् आदर्शभूतः वर्तते। अत्र बुद्धेश्वर जी संभवेत् चेत् सर्वेषु अपि पुराणेषु मातुः पितुः किं वैशिष्ट्यम् इति समयेन प्रस्तोतुम् इच्छामि एकैकं पुराणं कृत्वा इति। यतोहि अनेनैव व्याजेन विषयः पुरतः समागच्छेत्। ये प्रायः पुराणानि न पठन्ति वा न जानन्ति वा तेऽपि कथमपि जानीयुः पुराणानि प्रति तेषामपि प्रवृत्तिः भवेत्। अतएव यानमागतमस्ति, क्षम्यतां, प्रणामः प्रणामः। तिवारी महोदय लेफ्ट कृतम्। शैलेश जी, शायद नेट का थोड़ा प्रॉब्लम हो रहा है। शैलेश जी सुनते हैं? शैलेश जी लेफ्ट कृतम्। हाँ, वो रास्ते में नेट का प्रॉब्लम बता रहे थे। हाँ, तरी अस्तु, अत्रैव अस्य अध्यायस्य परिसमाप्तिं घोषयामः। पुनश्च परवर्तिनि पर्याये एनं विषयम् उल्लेख्य वयं तावत् व्याख्यानं कुर्मः। वस्तुतः भारते ज्ञान परम्पराम् आश्रित्य इदानीं कार्यक्रमः सर्वत्र प्रचलमानः अस्ति। सर्वत्र विद्यालये महाविद्यालये अपि पितृमातृमहत्त्वं गुरुमाहात्म्यं शिक्षकस्य कर्तव्यं छात्रस्य कर्तव्यम् इत्यादि विषयम् उल्लेख्य अस्माकं सामान्यसभा कर्तुं शक्यते। तर्हि अद्य अस्माभिः सह संयुक्ताः सन्ति बहवः विद्वांसः। सर्वेषां कृते अहं तावत् साधुवादं ज्ञापयामि। अतनु महोदय तु विदेश विश्वविद्यालये प्रवेशं कर्तुम् इच्छति। अस्मदीयाः छात्राः नारायण महोदय केरलतः, वल्लभीन्द्र सम्बलपुरतः, सोमेली देई गंगाधर मेहर विश्वविद्यालयतः, प्रशांत कुमार दास महोदयाः अपि सन्ति अस्माकं ईट्स्तः, गतिकृष्ण पाणिग्राही महोदय झारखंडतः, कुलदीप कुमार महोदय लाल बहादुर शास्त्री विश्वविद्यालयतः, नारायण नमोदरी महोदयाः केरलतः, सावित्री मैडम अस्माकं मातृकल्पा देवी पुरीतः, संतोषराम कलकत्तातः, उमाकान्त पंडा महोदयाः वाईडी अपि सन्ति। न ज्ञायते नाम। आनंदी महोदय अस्ति प्रायशः, उपेन्द्र महोदय अपि सन्ति।
तर्यानेनैव प्रकारेण ये सर्वत्र उपस्थिताः सर्वेषां कृते साधुवादं ज्ञापयामः। उमाकान्त पण्डा महोदय इदानीं सम्प्रार्थ्यन्ते यत् शान्तिमन्त्रम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरि ओम। ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। अस्तु, पण्डा महोदयेभ्यः अपि धन्यवादं व्याहरामः। सर्वे उद्घाटयन्तु, अन्वित कुर्वन्तु, विश्वकल्याणार्थं प्रार्थनां करिष्यामः। सर्वे शांति